श्री शिवरक्षाय स्तोत्रम। शिवरक्षा स्तोत्र एक ऐसा स्तोत्र है जो भगवान शिव की शरण में आने वाले भक्तों को अनेक प्रकार के लाभ प्रदान करता है। यह स्तोत्र न केवल भौतिक सुख समृद्धि प्रदान करता है बल्कि आध्यात्मिक उन्नति का मार्ग भी प्रशस्त करता है। यह स्तोत्र भक्तों को सभी प्रकार के संकटों, दुखों और नकारात्मक शक्तियों से बचाता है। भगवान शिव अपने भक्तों को हमेशा सुरक्षित रखते हैं। इसके अलावा समस्त मनोकामनाओं को पूर्ण करने वाला भगवान महादेव का यह चमत्कारी स्तोत्र है। सकारात्मक ऊर्जा को बढ़ाने वाला और आत्मविश्वास को बनाने वाला भगवान शिव का यह चमत्कारी स्तोत्र श्रद्धा और भक्ति के साथ में श्रवण करें। आइए श्रवण करते हैं। श्री शिवरक्षा स्तोत्रम विनियोगः। अस्य श्री शिवरक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः श्री सदाशिवप्रीत्यर्थं शिवरक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधर शिरा पातु भालं अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां श्रुतिकंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकिदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटी व्याघ्राजिनम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरु महेश्वरः पातु जानुनी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुण सिंधु सर्वांगानि सदाशिवः। एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कंठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधर शिरा पातु भालं अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां श्रुतिकंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकिदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः
नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जान्नी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणसिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभक्त्या कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरतं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधर शिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंदरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जान्नी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणसिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभक्त्या कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरतं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधर शिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंदरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु
जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुण सिंधु सर्वांगानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठे सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभक्त्या कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायण स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरशिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकिदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुण सिंधु सर्वांगानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठे सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभक्त्या कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायण स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरशिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकिदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुण सिंधु सर्वांगानि सदाशिवः
एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरशिरा पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णौ सर्पविभूषण। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां सितिकन्दरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनम्बरः। शक्तिनी पातु दीनार्ता शरणागतवत्सला। उरुमहेश्वरः पातु जान्नी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणसिन्धु सर्वाङ्गानि सदाशिवः। एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरशिरा पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णौ सर्पविभूषण। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां सितिकन्दरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनम्बरः। शक्तिनी पातु दीनार्ता शरणागतवत्सला। उरुमहेश्वरः पातु जान्नी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणसिन्धु सर्वाङ्गानि सदाशिवः। एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये
त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभक्त्या कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरशिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जान्नी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणसिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभक्त्या कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरशिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जान्नी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणसिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभक्त्या कण्ठे
तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरशिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जान्नी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणसिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या बिभर्त्य कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरशिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जान्नी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणसिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या बिभर्त्य कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्।
श्रीशां सदाशिवार्पणमस्तु। चरतं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरशिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जान्नी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणसिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठे सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभक्त्या कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायण स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरतं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरशिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जान्नी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणसिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठे सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभक्त्या कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायण स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरतं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं
गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधर शिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंदरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकिदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जान्नी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणसिन्धु सर्वांगानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्त्य कंठे तस्य वश्यं जगत्त्रयम् इमां नारायण स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधर शिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंदरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकिदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जान्नी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणसिन्धु सर्वांगानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्त्य कंठे तस्य वश्यं जगत्त्रयम् इमां नारायण स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधर शिरा पातु भालम् अर्धेन्दुशेखरः
नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंदरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला गुरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुण सिंधु सर्वांगानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभक्त्या कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायण स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरा पातु भालं अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंदरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला गुरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुण सिंधु सर्वांगानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभक्त्या कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायण स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरा पातु भालं अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु
कन्धरांसितिकन्दरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जान्नी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणसिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या बिभर्त्या कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरशिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्दरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सला उरुमहेश्वरः पातु जान्नी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणसिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या बिभर्त्या कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरशिरा पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्दरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक्
हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सला उरुमहेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणसिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करन्नामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु।